अथ चतुर्थोऽध्यायः। हरिः ओं। विभ्राट् बृहत् पिबतु सौम्यं मदद्वायुर्ददयज्ञपता वविहतृतां वातजूतो जो अभिरक्षतित्कमना प्रजाः उपकपुरुधा विराजति उदुत्यन् जातवेदसन् देवं वहन्ति केतवः दृश्ये विश्वाय सूर्यं जेना पावकचक्षुषा भुरण्यन्त्यञ्जनाम् अनु त्वं वरुण पश्यसि देव्या वध्वर्जु आगतगं रथेन सूर्यत्वचा मध्व्या जग्नगं समञ्जाते तं प्रतग्नथा यं वै नश्चित्रं देवानाम् तं प्रतग्नथा पूर्वथा विश्वते मथा ज्येष्ठतातिं बर्हि खड्गं स्वर्विदाम् प्रतीचीनां प्रजनन्दो हसेदुनिमाशुन् जयन्तमनुयासु वर्धसे अयं वै नश्चोदयत् प्रश्निर्गर्भाज्योतिर्जरायु रजसो विमाने इममपाकोसाङ्गमे सूर्यशशिशून्न विप्रा मतिभिरिहन्ति चित्रं देवाना मुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगं सूर्य आत्मा जगतस्तस्थुकश्च आन एडार्भिविदते सुषस्ति विश्वानरः सविता देव एतुम् अपि यथा जुवा नो मत्सथानो विश्वं जगदभिपित्वे मनीखा जदद्कत्र वत्रहनुदगा अभिसूर्य सर्वत दिन्द्रते वशे तरणिर्विश्वदर्शतो ज्योतिक्रदसि सूर्य विश्वमा वासिरोचनम् तत्सूर्यस्य देवत्वं तन्महित्वं मध्यया कर्तुर्विततकं संजभारम् जदेदयुक्तहरितः सदस्था दादधात्री वासस्तनुते सिमस्मयि तन्मित्रस्य वरुणस्य विचक्षे सूर्यो रूपं कृणुते द्योरूपस्ते अनन्तमन्यदृश्य दस्यपाजः कृष्णमन्यदधरितः संवरन्ति वण्महाम् असि सूर्यवडादित्यमहाम् असि महस्ते सतो महिमा वनस्ते दादेवमहाम् असि बट्टसूर्यसवसा महाम् असि सत्रादेवमहाम् असि महन्ना देवानां सूर्यः पुरोहितो विभुज्योतिरदाभ्याम् श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन् नदीधिमम् अद्या देवा उदिता सूर्यसनिर्गं हसः प्रिप्रत्या नरवद्यात तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतद्योः आकृष्णे नरजसा वर्तमानो निवेशयन्नमर्त्यं मर्त्यांच हिरण्ययेन सविता रथेन देवो जातिभुवनानि पश्यन् इति चतुर्थोऽध्यायः।